नमस्कारः प्रियाणि मित्राणि। पूर्वस्मिन् पाठे सामान्यत्वेन मीमांसाशास्त्रम् इत्युक्ते किम्, मीमांसाशास्त्रस्य के प्रसिद्धाः आचार्याः, मीमांसा परिभाषा ग्रन्थस्य कः आशयः, मीमांसायाः मीमांसा इति पदस्य कः अर्थः, मीमांसा ग्रन्थस्य जैमिनीकृतसूत्राणां स्थित अथवा सूत्रेषु स्थित प्रथमसूत्रस्य अर्थः कः इति विषयान् वयं ज्ञातवन्तः आस्म। इदानीं द्वितीये पाठे वयं मीमांसापरिभाषा ग्रन्थस्य आरम्भं कुर्मः। तत्र विषयान् परिपश्यामः, के विषयाः अत्र चिन्तनीयाः वर्तन्ते, कान् विषयान् वयं पठिष्यामः अस्मिन् पाठे। तत्र वयं मङ्गलाचरणं पठिष्यामः, धर्माधर्मनिरूपणं वयं ज्ञास्यामः, वेदद्वैविध्यं वयम् अवगमिष्यामः, ब्राह्मणवाक्यभेदान् वयं पठिष्यामः, कर्मोत्पत्तिवाक्यं वयं ज्ञास्यामः, गुणवाक्यं वयं पठिष्यामः, फलवाक्यनिरूपणस्य विषये वयं सम्यक्तया ज्ञास्यामः, फलाय गुणवाक्यम् इति विषयस्य अपि वयं चिन्तनं करिष्यामः, सगुणकर्मोत्पत्तिवाक्यं किम् इत्युक्ते तस्य अभिप्रायः कः भवति इत्यपि वयं चिन्तयिष्यामः। अनन्तरं सफलकर्मोत्पत्तिवाक्यं किं भवति इति विषयमपि वयं ज्ञास्यामः। सर्वादौ वयं जानीमः, भारतीयायां परम्परायां कस्यचिदपि ग्रन्थस्य आरम्भे मङ्गलाचरणं क्रियते। सर्वोऽपि आचार्याः ग्रन्थस्य निर्विघ्नसमाप्तिः स्यात् इति कारणेन मङ्गलाचरणं करोति। अस्मिन्नपि ग्रन्थे तद्वदेव मङ्गलाचरणं विहितं वर्तते। मङ्गलाचरणं वयं पश्यामः किं वर्तते। सूर्यनारायणं वन्दे देवीं त्रिपुरसुन्दरीं गुरून् अधिगतार्थांश्च निरन्तरम् अहं भजे। अहं भजे, अहम् इत्यस्य अभिप्रायः वर्तते कृष्णयज्वः, अहं भजे। निरन्तरं कथमिव भजे, तर्हि निरन्तरं भजे, सर्वदा भजे। कान् भजे, तर्हि सूर्यनारायणं वन्दे, सूर्यनारायणं वन्दे। अन्यच्च त्रिपुरसुन्दरीं देवीं वन्दे, त्रिपुरसुन्दरीं देवीम् अपि अहं प्रणमामि। वन्दे इत्युक्ते प्रणमामि। गुरून् अधिगतार्थांश्च, ये गुरवः सर्वान् अपि अर्थान् जानन्ति, बोधने च पारङ्गताः वर्तन्ते, तान् गुरून् अधिगतार्थांश्च निरन्तरम् अहं भजे। भजे नाम तेषां शुश्रूषां कुर्यां, कुर्वे इत्यादि अर्थाः भवितुमर्हन्ति। अन्यच्च बालानां शास्त्रसिद्धार्थ लेशबोधाय धीमतां मीमांसा परिभाषेयं क्रियते कृष्णयज्वना। कृष्णयज्वना मीमांसा परिभाषा क्रियते। कथमिव मीमांसा परिभाषा क्रियते? बालानां धीमतां, बालानां धीमतां नाम ये बुद्धिमन्तः वर्तन्ते तेषामपि बालानां च शास्त्रसिद्धार्थलेशबोधाय, शास्त्राणां सिद्धार्थस्य समग्रार्थबोधाय मीमांसा परिभाषेयं क्रियते। अस्य मीमांसा परिभाषा ग्रन्थस्य रचना कृष्णयज्वना विधीयते, क्रियते इति भावार्थः। अत्र प्रथमः विषयः कः इत्युक्ते धर्माधर्मनिरूपणं। धर्मः कः, अधर्मः कः। वेदे धर्मस्य विभिन्नं स्वरूपं वर्णितमस्ति। सर्वेषु अपि ग्रन्थेषु धर्मः सुसम्यक्तया प्रतिपादितः वर्तते। अत्र धर्मस्य अधर्मस्य च स्वरूपं किं? यदा उत्तमस्य स्वरूपविषये वयं जानीमः तदा उत्तमं प्रति अस्माकं प्रवृत्तिः भवति, दुर्जनात् अस्माकं निवृत्तिः भवति, यतः दुर्जनमपि वयं ज्ञातवन्तः स्मः। अत्र वयं धर्माधर्मनिरूपणं प्राप्स्यामः। धर्मः कः, अधर्मः कः, तदा एव प्रवृत्तिः निवृत्तिः गुणदोषबलेनेव
वयं प्रवृत्ताः निवृत्ताः भवामः इति कृत्वा मीमांसादर्शने सर्वादौ यः विषयः वर्णितः वर्तते सः अस्ति धर्माधर्मनिरूपणम् इति। तत्र यः खलु महिर्षिणा जैमिनिना द्वादशलक्ष्ण्यां पूर्वमीमांसायां धर्माधर्मौ एव अनुष्ठानोपयोगितया विचारितौ। नाम धर्माधर्मौ अनुष्ठानरूपौ उत अनुष्ठाने अनयोर्द्वयोः आवश्यकता भवति इति कारणेन आदौ अनयोः द्वयोः धर्माधर्मयोः विचारः कृतः। आदौ मया उक्तमेव धर्मं यावत् न जानीमः अधर्मं यावत् पर्यन्तं न जानीमः तावत् पर्यन्तम् अस्माकं प्रवृत्तिः भवितुं नार्हति। तत्र वेदबोधित इष्टसाधनताको धर्मः नाम वेदप्रतिपादितं यद्वर्तते इष्टसाधनताकः धर्मः, इष्टं साधयति च यः सः धर्मः। नाम वेदरहितत्वं यत्र वर्तते वेदनिषिद्धत्वं यत्र वर्तते सः धर्मः न वेदबोधित इष्टसाधनताको धर्मः इति धर्मस्य लक्षणम्। नाम वेदप्रतिपादितः यः विषयः वेदे वर्णितः विषयः एव धर्मः। यथा यागादिः दृष्टान्तत्वेन वयम् अवगच्छामः। यागादिः नाम वेदेषु प्रतिपादितमस्ति होमः करणीयः। तर्हि होमः करणीयः इति कारणेन वेदबोधित इष्टसाधनताको वर्तते होमः। तस्य होमस्य प्रतिपादने धर्मः वर्तते। उदाहरणत्वेन यागादि अत्र वयं चिन्तयामः। धर्मस्य लक्षणं किमिति चेत् वेदबोधित इष्टसाधनताको धर्मः इति। अधर्मस्य लक्षणमपि चिन्तयामः सममेव। अधर्मः इत्युक्ते कः? तत्र वेदबोधित अनिष्टसाधनताको अधर्मः। नाम वेदबोधित अनिष्टसाधनताको यः वर्तते सः अधर्मः वर्तते। नाम वेदे यस्य निषिद्धत्वं प्रतिपादितमस्ति नाम आचरणमिदं व्यक्तिना न करणीयम् इति एवं भूतः विषयः यत्र प्रतिपादितः वर्तते सः विषयः वर्तते अधर्मः। न करणीयं तत् करोति तर्हि सः भवति अधर्मः। सः वर्तते कलञ्जभक्षणादिः। यतः वेदे निषिद्धत्वमस्ति कलञ्जभक्षणं मास्तु। यदि कश्चन करोति तर्हि कलञ्जभक्षणेन अधर्मः समुत्पद्यते। अतः अधर्मः धर्मश्च वेदबोधितः यः वर्तते बोधबोधितः इष्टसाधनताको धर्मः वेदबोधित अनिष्टसाधनताको अधर्मः। अधर्मः सः एव वर्तते यस्य वेदे निन्दनमस्ति निषिद्धत्वमस्ति इति। तयोश्च वेदः स्मृतिः आचारश्च प्रमाणम्। तयोः इत्युक्ते अनयोः द्वयोः धर्मस्य अधर्मस्य च वेदः स्मृतिः आचारश्च प्रमाणं वर्तते। नाम वेदे यत् प्रतिपादितमस्ति वेदे यच्चिन्तनं कृतमस्ति तद् आधारेण जीवनस्य नियन्त्रणं तद् आधारेण जीवनस्य चालनं तर्हि तद् वर्तते प्रमाणं वेदे लिखितं। स्मृतिग्रन्थेषु अपि प्रतिपादितमस्ति तदपि प्रमाणमस्ति। तत्र तयोः प्रमाणं किम् इत्युक्ते तदा प्रतिपाद्यते वेदः स्मृतिः आचारश्च। आचारः आचारः केषाम् आचारः? दुष्टानाम् आचारः न सज्जनानाम् उपयुक्तजनानाम् उत्तमानाम् आचारः। तत्र वेदः स्वतन्त्रं प्रमाणं। वेदः यः वर्तते सः वेदः तु स्वतन्त्ररूपेण प्रमाणं वर्तते। इतरौ तु वेदमूलकतया। अभिप्रायः कः इति चिन्तयामः तर्हि वेदः तु परमसत्तारूपेण प्रतिष्ठितः वर्तते। वेदस्य स्वयमेव प्राधान्यमस्ति। वेदस्य स्वयमेव तादृशं सामर्थ्यमस्ति यत् सामर्थ्यं तस्य प्रामाण्यं साधयति। इतरौ नाम स्मृतिः आचारश्च वेदमूलकतया प्रमाणं। यदि तत्र वेदप्रतिपादितत्वमस्ति वेदेन सह आचार्यस्य
पुनश्च स्मृतेः यदि संपृक्तता अस्ति तदा स्मृतेः आचार्यस्य च प्रामाण्यम् अस्ति इति अवगन्तुं शक्यते। वेदद्वैविध्यं, तत्र वेदो द्विधः, मन्त्ररूपः ब्राह्मणरूपश्च। वेदः द्विधः वर्तते, एकः मन्त्ररूपः अपरश्च ब्राह्मणरूपश्च। तत्र तयोः प्रतिपादनमपि चिन्तयामः। मन्त्ररूपः वेदः कीदृशः भवति, ब्राह्मणरूपः वेदः च कीदृशः भवति। तत्र प्रयोगकालीन अर्थस्मरणहेतुतया मन्त्राणाम् उपयोगः इति वक्ष्यते। नाम प्रयोगकालीन अर्थस्मरणहेतुतया, प्रयोगः इत्युक्ते कः, प्रयोगः वेदमन्त्राणां प्रयोगः कथं क्रियते, तदा प्रयोगो नाम अनुष्ठानं तत्कालीनम् इत्यर्थः। नाम अनुष्ठानकाले अर्थस्मरणहेतुतया मन्त्राणाम् उपयोगः। मन्त्राणाम् उपयोगः कथं क्रियते, नाम यदा अनुष्ठानं विधीयते तस्मिन् काले मन्त्राणाम् उपयोगः भवति इति अनन्तरं वक्ष्यते। तस्य विधानम् अस्माभिः करिष्यते इति कथयति ग्रन्थकारः। विधायकं वाक्यं ब्राह्मणं। द्वितीयः विषयः, नाम वेदस्य द्वैविध्यम् इति प्रतिपादितं वर्तते। तत्र मन्त्ररूपत्वं ब्राह्मणरूपत्वं च। मन्त्ररूपत्वम् इत्युक्ते प्रयोगकालीन अर्थस्मरणहेतुतया मन्त्राणाम् उपयोगः भवति। पुनश्च ब्राह्मणम् इत्युक्ते विधायकं वाक्यं ब्राह्मणम्। ब्राह्मणमतिरिच्य यत्किमपि वर्तते, नाम येन वाक्येन विधानं क्रियते, तद्वाक्यं ब्राह्मणम्। नाम एतौ द्वौ विहाय यद्वर्तते तस्येषो अर्थवादः। एतौ अतिरिच्य, नाम मन्त्ररूपं विहाय ब्राह्मणरूपं च विहाय वेदभागं विहाय यत्किमपि वर्तते अवशिष्टं भवति तच्छेषो अर्थवादः। सः भवति अर्थवादः। अर्थवादः कः इति प्रश्नः यदा उदेति तदा उत्तरं शास्त्रकारः कथयति, तस्य विधेयप्राशस्त्यप्रतीतिजननद्वारा विधिवाक्यैकवाक्यतया प्रामाण्यम् इति वक्ष्यते। इत्युक्ते विधेयप्राशस्त्य, विधेयस्य स्तुति प्रतीतिजननद्वारा, प्राशस्त्य इत्युक्ते तस्य प्रशंसनं, तत्प्रतीतिद्वारा विधिवाक्यैकतया, विधिवाक्ये कथं तस्य संगतिः भवति, कथं तस्य प्रामाण्यमस्ति इति यस्य भवति सः अर्थवादः। सः तु विस्तरेण अग्रे वक्ष्यते। अर्थवादः कः इत्युक्ते तस्य वर्णनं शास्त्रकारः अग्रे करिष्यति, अग्रे तस्य प्रतिपादनं भविष्यति इति। ब्राह्मणवाक्यभेदाः, ब्राह्मणवाक्यानि कानि कानि वर्तन्ते तेषां भेदानादौ पश्यामः। तच्च अनेकविधं, तानि च वाक्यानि यानि वर्तन्ते तानि अनेकविधानि वाक्यानि वर्तन्ते। तानि च यथाक्रमेण वयं पश्यामः। प्रथमं कर्मोत्पत्तिवाक्यं, द्वितीयं वाक्यमस्ति गुणवाक्यं। कथम् एतेषां वाक्यानां प्रतिपादनमस्ति तदपि वयम् इदानीमेव उदाहरणमाध्यमेन चिन्तयिष्यामः। कर्मोत्पत्तिवाक्यं प्रथमं वाक्यं, द्वितीयं गुणवाक्यं, तृतीयं फलवाक्यं, चतुर्थं फलाय गुणवाक्यं, पंचमं सगुणकर्मोत्पत्तिवाक्यम् इत्यादि भेदात्। इत्यादीनि पंचभेदानि वर्तन्ते। आदौ कर्मोत्पत्तिवाक्यं किम् इति वयं पश्यामः। तत्र येन वाक्येन कर्मोत्पत्तिवाक्यम् इति प्रतिपादयति। येन वाक्येन इदं कर्म कर्तव्यम् इति बोध्यते, तत् कर्मोत्पत्तिवाक्यम्। वाक्यानि बहूनि भवन्ति। एकं वाक्यं बोधयति, अनेन वाक्येन इदं कर्म कर्तव्यम्, भवान् एवं करोतु इति बोध्यते, तद्वाक्यं वर्तते कर्मोत्पत्तिवाक्यं। नाम कर्म कर्तुं यद्वाक्यं बोधयति। यथा दृष्टान्तत्वेन वयम् अवगन्तुं शक्नुमः। यथा अग्निहोत्रं जुहोति इति। अग्निहोत्रं जुहोति, किं जुहोति, तर्हि अग्निहोत्रं जुहोति। अत्र अग्निहोत्रहोमः कर्तव्यतया विधीयते। किं विधीयते, तर्हि अग्निहोत्रहोमः विधीयते। नाम जनेन किं कर्तव्यम्, अग्निहोत्रं कर्तव्यम्। अत्र
वाक्येन अनेन नाम अग्निहोत्रं जुहोति इत्यनेन वाक्येन कस्य विधानं क्रियते? तर्हि अग्निहोत्रस्य विधानं क्रियते। कथं विधानं क्रियते? कर्मत्वेन विधानं क्रियते। नाम किं कर्तव्यं जनेन किं करणीयं? तर्हि अग्निहोत्रहोमः करणीयः। वाक्यमिदं कर्मोत्पत्तिवाक्यं वर्तते इति चिन्तनम् अस्माकं। शास्त्रकारः कथयति इदं कर्म कर्तव्यम् इति येन ज्ञायते तद्वाक्यं कर्मोत्पत्तिवाक्यम् इति। द्वितीयं च वाक्यं वर्तते गुणवाक्यं। प्रथमं वाक्यं यदस्माभिः दृष्टं तत्र आसीत् अग्निहोत्रं जुहोति इति वाक्यम्। इदानीं गुणवाक्यं कीदृशं वाक्यं भवति तत् पश्यामः। विहिते कर्मणि इदानीं पूर्वं किं कर्म उक्तमासीत्? कर्मोत्पत्तिवाक्ये कर्म उक्तमासीत् अग्निहोत्रम् इति कर्म उक्तमासीत्। अग्निहोत्र होमः कर्तव्यः इति कर्म उक्तमासीत्। विहिते कर्मणि नाम अग्निहोत्र होमे तद्रूपकर्मणि तद अंगतया द्रव्यदेवतादिविधायकं वाक्यं गुणवाक्यं। तद अंगरूपेण द्रव्यत्वेन वा द्रव्यदेवता विधायकं यद् वाक्यं भवति तद्वाक्यं भवति गुणवाक्यं। यथा चिन्तयामः एतस्य पूर्ववाक्यं यावत्पर्यन्तम् अत्र सम्पृक्तं न कुर्मः तावत्पर्यन्तं कदाचित् अर्थावगमः अस्माकं न जायेत। नाम अग्निहोत्र होमे तद अंगतया किं करणीयम्? अग्निहोत्र होमे तर्हि दध्ना जुहुयात्। इदानीं द्रव्यत्वेन कस्य विधानं जातं? दध्ना विधानं जातम् इति। अतः वाक्यम् अत्र किं? दध्नः जुहुयात् इति वाक्यम्। अत्र होममुद्दिश्य अंगतया दधि विधीयते इति गुणवाक्यं। नाम अंगतया दध्नः विधानं क्रियते। अतः वाक्यमिदं दध्नः जुहुयात् इति वाक्ये दधि इति पदं कीदृशं पदम् अस्ति? गुणवाक्यं। कर्मांगतया विहितत्वेन दद्यादेः गुणत्वं। नाम कर्मत्वेन ददेः विधानमस्मिन् वाक्ये कृतं वर्तते इति कारणेन दधे कर्मत्वं सिद्धमस्ति। अतः दध्नः जुहुयात् इति वाक्यं गुणवाक्यम् इति। अनन्तरं किञ्चित् चिन्तनमागतम्। अत्र वयं पश्यामः किमिति। अत्र होमस्य उद्देश्यत्वं नाम होमे किमस्ति? पूर्वं होमः विहितः, द्वितीयं गुणत्वेन दधि विहितं। किञ्चित् एतद् अयं विषयः स्पष्टतया अङ्गीकरणीयः। एकः होमः वर्तते तत् कर्मोत्पत्तिवाक्ये कर्मरूपेण होमस्य विधानमस्ति। द्वितीयमस्ति तत्र गुणत्वेन अंगत्वेन अंगतया विहितमस्ति दधि। एकत्र अस्ति होमः, अपरत्र अस्ति दधि। इदानीं यः होमः वर्तते तस्मिन् होमे उद्देश्यत्वम् अस्ति। द्वितीयं तस्मिन्नेव होमे अनुवाद्यत्वम् अस्ति। तस्मिन्नेव होमे प्राधान्यं च अस्ति। कथमस्ति पश्यामः। स्पष्टतया लिखितमस्ति शास्त्रकारेण। अत्र होमस्य उद्देश्यत्वं नाम मानान्तरप्राप्तत्वे सति विधेयान्वयितया निर्देशत्वम् उद्देश्यत्वम्। इदानीं प्रथमं वाक्यं यदासीत् तदासीत् अग्निहोत्रं जुहोति। द्वितीयं वाक्यमासीत् दध्ना जुहुयात्। प्रथमवाक्येन होमः प्रतिपादितः एव आसीत्। मानान्तरप्राप्तत्वे सति विधेयान्वितया निर्देशत्वम्। इदानीं द्वितीयवाक्ये दध्ना जुहोति इत्यस्मिन् वाक्ये पुनः तस्यैव होमस्य मानान्तरप्राप्तत्वे होमः यः आसीत् सः होमः पूर्वस्मिन् वाक्ये प्रतिपादितः वर्तते। यद्यपि पुनः तस्यैव वाक्यस्य पुनः द्वितीयेन वाक्येन इदानीं प्रतिपादनमस्ति। मानान्तरप्राप्तत्वे सति विधेयान्वयितया निर्देशत्वम्। इदानीं विधेय अन्वितया यस्य विधानमस्ति तस्य अन्वितया इदानीं पुनः निर्देशत्वमस्ति इति कारणेन होमस्य उद्देश्यत्वमस्ति। तस्यैव मानान्तरप्राप्तस्य पुनः कथ्यमानरूपत्वम् अनुवाद्यत्वम्। पूर्वं निर्देशत्वमस्ति इति कारणेन उद्देश्यत्वमस्ति। पुनः द्वितीयवाक्ये
तस्यैव पुनः मानांतर प्राप्तस्य पुनः कथ्यमान रूपत्वं पुनः तस्यैव विधानं कृतं केन ददना जुहुयात् इति तेनैव धातुना तस्य प्रतिपादनं कृतम् इति कारणेन इदानीं तस्यैव अनुवाद्यत्वम् अपि अस्ति होमस्य एव अनुवाद्यत्वम् अस्ति दद्यादि गुणान्वितया प्राधान्यञ्च दद्यादि इति गुणः वर्तते दद्यादि गुणान्वितया अत्र गुणे तस्य अन्वयः वर्तते इति कारणेन तस्यैव प्राधान्यम् अपि अस्ति अतः अत्र त्रिकम् एकं तिष्ठति किं किं त्रिके किम् अस्ति एकमस्ति उद्देश्यत्वं द्वितीयमस्ति अनुवाद्यत्वं तृतीयमस्ति प्राधान्यञ्च एतत् त्रयमपि त्रक् रूपेण एकः त्रकः निर्मीयते अयं तत्र तिष्ठति द्वितीयञ्च दद्यादेः मानान्तर अप्राप्त्वात् अत्रैव विधेयत्वम् इदानीं ददेः मानान्तर अप्राप्तत्वात् अत्रैव विधेयत्वं दधि यद् वर्तते तद् अन्येन वाक्येन इदानीं यावत् प्रतिपादितं नास्ति अप्राप्तत्वात् अत्रैव विधेयत्वं दधिनि विधेयत्वमस्ति होमसाधनत्वच्च होमोपेक्षया गुणत्वम् अत्रैव गुणत्वमपि वर्तते पुरुषेण अनुष्ठीयमानत्वाच्च उपादेयत्वं नाम दध्नि अपि त्रयः विषयाः वर्तन्ते एकं विधेयत्वं द्वितीयं गुणत्वं तृतीयञ्च उपादेयत्वं तत्रापि त्रयः विषयाः आसन् अत्रापि त्रयः तर्हि एकं त्रकम् अत्रापि तिष्ठति अत्र मानान्तर प्राप्तत्वं मानान्तर ज्ञातत्वम् अत्र यत् पदमागतं वारं वारम् एकं पदमागतम् अस्ति मानान्तर अप्राप्तत्वात् मानान्तर प्राप्तत्वात् प्राप्तत्वम् इत्यस्य अर्थः वर्तते ज्ञातत्वम् इति अन्यप्रमाणेन प्राप्तस्य इति अप्राप्तत्वं नाम अज्ञातत्वम् अस्मिन् वाक्ये किमस्ति मानान्तर अप्राप्तत्वात् अप्राप्तत्वात् इत्युक्ते अज्ञातृत्वात् इति पूर्वस्मिन् वाक्ये आसीत् मानान्तर प्राप्तत्वात् अत्र अस्ति मानान्तर अप्राप्तत्वात् अप्राप्तत्वात् इत्युक्ते अज्ञातत्वात् पुनश्च अज्ञातत्वात् नाम अप्राप्तत्वात् इत्युक्ते अज्ञातृत्वात् इति अर्थः अवगन्तव्यः फलवाक्यनिरूपणम् इदानीं क्रियते तत्रापि त्रिकम् अत्रापि त्रिकं तिष्ठति इति पृथक्तया अवगन्तव्यम् अत्र केचन सन्देहाः अपि वर्तन्ते किन्तु अत्र ते सन्देहाः नैव उपस्थाप्यन्ते शङ्काः अपि सन्ति ताः अत्र न उपस्थाप्यन्ते फलवाक्यनिरूपणम् उत्पन्नस्य कर्मणः फलाकाङ्क्षायां फलसम्बद्धबोधको विधिः फलविधिः उत्पन्नस्य कर्मणः फलाकाङ्क्षायां यत् कर्म वयं कुर्मः यस्य कर्मणः विधानं वर्तते तस्य फलाकाङ्क्षया नाम फलं विना कोऽपि जनः प्रवृत्तो न भवति फल आकाङ्क्षया फलसम्बन्धबोधको विधि फलविधिः फलसम्बन्धस्य बोधकः यः विधिः वर्तते सः विधिः वर्तते फलविधिः यथा अग्निहोत्रं जुहुयात् स्वर्गकामः किमर्थम् अग्निहोत्रं जुहुयात् इदानीं पश्यन्तु उत्पन्नस्य कर्मणः अग्निहोत्रस्य उत्पन्नं कर्म किम् अग्निहोत्रं तस्य फलाकाङ्क्षया किमर्थम् अहं किमपि कार्यं कुर्याम् अध्ययनं तर्हि किमर्थं गमनं तर्हि किमर्थं शयनं तर्हि किमर्थं भोजनं तर्हि किमर्थम् इति प्रश्नः यत्र भवति तत्र तस्य फलम् अपि किमपि भवेत् खलु फलसम्बन्धबोधको सम्बन्धबोधको यः विधिः सः भवति फलविधिः तस्यैव नाम वर्तते फलवाक्यनिरूपणं यथा अस्मिन् वाक्ये वयम् अवगन्तुं शक्नुमः अग्निहोत्रं जुहुयात् स्वर्गकामः किं जुहुयात् अग्निहोत्रं जुहुयात् नाम किं कुर्यात् सः स्वर्गं यः इच्छति सः किं कुर्यात् तेन किं करणीयं तर्हि अग्निहोत्रं तेन करणीयं किमर्थम् अग्निहोत्रं करणीयं स्वर्गकामः यदि स्वर्गम् ईहते यदि स्वर्गम् इच्छते तर्हि तेन अग्निहोत्रं करणीयम् एतद् वाक्यं यद् वर्तते तद्वाक्यमस्ति फलवाक्यनिरूपणं नाम फलवाक्यम् इति एतद् वाक्यम् उच्यते तदनु अत्र यः स्वर्गं कामयते सः तत्साधनत्वेन अग्निहोत्रनामकं होमं भावयेत्
यस्य स्वर्गं प्राप्तुम् इच्छा वर्तते सः किं कुर्यात् तत्साधनत्वेन अग्निहोत्रनामकं होमं भावयेत्। भावयति इत्युक्ते कुर्यात्, अग्निहोत्रं कुर्यात्। अग्निहोत्रवाक्य उत्पन्नस्य कर्मणः फलसम्बन्धो बोध्यते इति फलवाक्यमिदं। नाम अग्निहोत्रं किमर्थम् इति चेत् तर्हि तस्य फलं किं? तस्य फलमस्ति स्वर्गः इति। अतः एतद्वाक्यं यद् वर्तते तदस्ति फलवाक्यम् इति अस्माभिः अवगतमेव। पुनः अग्रिमवाक्यमस्ति फलाय गुणवाक्यं। फलाय गुणवाक्यम् इत्युक्ते प्राप्तं कर्म आश्रित्य फलाय गुणविधौ फलाय गुणवाक्यम् इत्युक्ते प्राप्तं कर्म आश्रित्य यत् कर्म अस्माभिः प्राप्तं तत्कर्म आश्रित्य फलाय गुणविधौ फलाय गुणवाक्यं। फलाय गुणविधौ फलनिमित्तं गुणविधिः यत्र क्रियते तद्वर्तते फलाय गुणविधि। नाम तस्य नाम अस्ति गुणवाक्यं। यथा दध्नेन्द्रियकामस्य जुहुयात् इति। कीदृशः जुहुयात् इति? तर्हि दध्ना इन्द्रियकामस्य जुहुयात् इति फलाय गुणवाक्यं वर्तते। नाम किं निमित्तं? इन्द्रियकामस्य दध्नः जुहुयात्। इदानीं किमपि फलम् इष्टं वर्तते तर्हि होमः दध्ना किमर्थम्? इन्द्रियकामस्य दध्ना जुहुयात् इति प्रतिपादनम्। एतद् वाक्यं यद् वर्तते तद् वर्तते फलाय गुणवाक्यम् इति। अत्र अग्निहोत्रवाक्योत्पन्नं होमम् आश्रित्य इन्द्रियफलाय दधिरूपो गुणो विधीयते। अत्र पश्यामः एकमेकं पदं स्वीकृत्य। अत्र इत्युक्ते अस्मिन् वाक्ये दध्नेन्द्रियकामस्य जुहुयात् इत्यस्मिन् वाक्ये अग्निहोत्रवाक्योत्पन्नम् अग्निहोत्र इत्यनेन वाक्येन उत्पन्नं होमम् आश्रित्य इन्द्रियफलाय फलं किमित्युक्ते इन्द्रियफलम् इन्द्रियफलाय दधिरूपो गुणो विधीयते। दधिरूपः गुणः विधीयते। नाम केन होमः करणीयः? इन्द्रियकामस्य दध्ना जुहुयात् इति विधानं कृतमस्ति इति कारणेन होमाश्रितेन दध्ना इन्द्रियरूपं फलं भावयेत्। होमाश्रितेन होम आश्रित यद् दधि वर्तते तद्द्वारा इन्द्रियरूपं फलं भावयेत्। किं फलं भावयेत्? इन्द्रियरूपं फलं भावयेत् इति। होमाश्रितेन होमकारणीभूतेन इत्यर्थः। होमाश्रितेन इत्युक्ते होमकारणीभूतः इत्यर्थः अस्माभिः अवगन्तुं शक्यते। अयमेव विधि यः विधिः वर्तते सः विधिः अस्ति गुणफलविधि इति। गुणकामविधिः अपि अयमेव विधिः उच्यते। अनेनैव विधिना फलमपि उत्पद्यते। नाम किम् इच्छति तस्य इच्छायाः पूरणं कथं जायते इत्यपि विषयः अत्र प्रतिपादितः भवति। अयमेव गुणफलविधिः इति उच्यते। अस्यैव नाम गुणकामविधिः अपि उच्यते इति। सगुणकर्मोत्पत्तिवाक्यं। सगुणकर्मोत्पत्तिवाक्यं चिन्तयामः। किमित्युक्ते द्रव्यदेवतादिगुणकर्मविधायकं वाक्यं सगुणकर्मोत्पत्तिवाक्यं। द्रव्यदेवतादिगुणकर्मविधायकं यद्वाक्यमस्ति तद्वाक्यं सगुणकर्मोत्पत्तिवाक्यम् अस्ति। यथा पश्यामः सोमेन यजेत् इति। यत्तस्मिन् वाक्ये अत्र सोमलता विशिष्टो यागो विधीयते। पश्यन्तु अस्मिन् वाक्ये गुण कर्म सहैव उक्तमस्ति। इदानीम् अत्र लक्षणयाः अर्थः प्रतिपाद्यते। सोमवता यज्ञः करणीयः। कीदृशः यज्ञः? सोमयज्ञः करणीयः इति कश्चन अर्थः अत्र द्योतितः भवति। इत्युक्ते सोमलता विशिष्टो यागो। नाम तस्य यागस्य नामपि सोमयागः वर्तते। तत्र गुणः अपि वर्तते उक्तः, कर्मपि तत्रैव विहितमस्ति। सोमेन इत्यत्र विषयद्वयमपि अस्ति। एकं तु गुणः अपि अस्ति,
केन सह यज्ञः, यथा तत्र आगतमासीत् होमः करणीयः, केन तर्हि तद् न, तर्हि गुणवाक्यं जातम्। अत्र तथा भिन्नमस्ति। अत्र सोमेन इत्युक्ते सोमयागः, सोमेन येन यः यागः सोमेन एव विधीयते सः यागः सोमेन यजेत्। अत्र कीदृशं वाक्यम् इति चेत् सगुणकर्मोत्पत्तिवाक्यम्। अत्र उभयमपि वर्तते। विशिष्टविधौ अपि विशेषस्य अर्थात् विधिः, अयं कश्चन विधिः, विशिष्टः विधिः अस्माभिः वक्तुं शक्यते। उभयत्र नाम उभयविषयः एकत्रैव अन्तर्भूतः वर्तते इति। अपरं किञ्चन वाक्यं वर्तते सफलकर्मोत्पत्तिवाक्यम् इति। तच्चिन्तयामः किमिति। क्वचित् कर्मोत्पत्तिवाक्यमेव फलसम्बन्धबोधकम् अपि भवति। क्वचित् कुत्रचित् कर्मोत्पत्तिवाक्यमेव, कर्मोत्पत्तिवाक्यं भवति, तद्वाक्यमेव फलसम्बन्धबोधकमपि भवति। यथा उद्भिदा यजेत् पशुकामः। अत्र पश्यामः तर्हि सफलकर्मोत्पत्तिवाक्यमिदं वर्तते। कथं सफलकर्म, फलपि अत्रैव विहितमस्ति। पशुकामः उद्भिदा, तर्हि पश्यन्तु फलमस्ति पशुकामः और उद्भिदा इति कर्म वर्तते। केन यजेत् पशुकामः, उद्भिदा यजेत्। अत्र सफलकर्मोत्पत्तिवाक्यमिदं वर्तते। नाम फलमपि उक्तमस्मिन्नेव वाक्ये और कर्मणः अपि प्रतिपादनं वर्तते। कर्मणः इत्युक्ते उद्भिदा, उद्भिदा इत्युक्ते यज्ञस्य नाम वर्तते। अनेन यज्ञेन यजेत् पशुकामः। अत्र उद्भिदनामको यागो लिखितमेव, वाक्यान्तराविहित एव। इदानीं यावत् यानि वाक्यानि अस्माभिः अधीतानि तत्र कुत्रापि उद्भिद इति पदं नागतमस्ति। तस्य प्रथमत्वेन अत्र प्रतिपादनमस्ति इति कारणेन तत्र सफलकर्मोत्पत्तिवाक्यम् इति एतद् वाक्यम् उच्यते। अत्र पशुकामस्य पशुफलाय वितीयते इति एकमेव इदं वाक्यं फलसाधनयागविधायकम् इति वाक्यम्। अस्मिन् वाक्ये विषयद्वयमपि प्रतिपादितमस्ति। फलं किम् इत्यपि प्रतिपादितमस्ति, कर्म किम् इत्यपि प्रतिपादितमस्ति इति कारणेन एतद् वर्तते वाक्यं सफलकर्मोत्पत्तिवाक्यम् इति। उपसंहारं चिन्तयामः। अस्मिन् पाठे वयं मङ्गलाचरणस्य महत्त्वं, मङ्गलाचरणं ग्रन्थादौ ग्रन्थमध्ये ग्रन्थान्ते च करणीयं, ग्रन्थसमाप्त्यर्थं करणीयम् इति मङ्गलाचरणरूपेण ज्ञातवन्तः। समाजस्य मूलभूतं धर्मम् अधर्मं नाम यः अधर्मः निवृत्तिप्रेरकः तं धर्मम् अपि वयं ज्ञातवन्तः। वेद प्रतिपादितव्यवहारं ब्राह्मणवाक्यभेदान् च वयम् अपठामः। अनेन पाठेन सामान्यत्वेन समाजे कथं जीवनं यापनीयं, वेदानां वाक्यानां कथं प्रयोगः करणीयः, तेषाम् अर्थः कथम् अस्माभिः अवगन्तुं शक्यते, कथं तानि वाक्यानि भिन्नभिन्नरूपाणि आश्रियन्ते इति सर्वं वयं ज्ञातवन्तः। एतमेव विषयम् अत्रैव वयम् उपसंहरामः। अग्रिस्मिन् पाठे वयम् अवशिष्टान् मीमांसाग्रन्थस्य